तं पतति प्रेषितं मनः येन प्राणः प्रथमः प्रैतियुक्तः येनेषितां वाचमिमां वदन्ति चक्षुश्रोत्रं क ऊदेवो युनक्ति श्रोत्रस्य श्रोत्रं मनसो मनो यद्वाचोह वाचं सौ प्राणस्य प्राणश्चक्षुषश्चक्षुरतिमुच्य धीराः प्रेत्यास्माल्लोकादमृता भवन्ति न तत्र चक्षुर्गच्छति न वाक्गच्छति नो मनो न विद्मो न विजानीमो यथैतदनुशिष्यादन्यदेव तद्विदिता दतो अविदिता दधि इति शुश्रुमा पूर्वेषां येनस्तद्व्याचचक्षिरे यद्वाचानभ्युदितं येन वागभ्युद्यते तदेव ब्रह्मत्वं विद्धि एतं यदिदमुपासते यन्मनसा न मनुते येन आहुर्मनोमतं तदेव ब्रह्मत्वं विद्धि एतं यदिदमुपासते यच्चक्षुषा न पश्यति येन चक्षुगुंषि पश्यति तदेव ब्रह्मत्वं विद्धि एतं यदिदमुपासते यश्रोत्रेण न शृणोति येन श्रोत्रमिदं श्रुतं तदेव ब्रह्मत्वं विद्धि एतं यदिदमुपासते यत्प्राणेन न प्राणिति येन प्राणप्रणीयते तदेव ब्रह्मत्वं विद्धि एतं यदिदमुपासते यदि मन्यसे सुवेदेति तद्ब्रह्मेवापि नूनं त्वं वेत्त ब्रह्मणो रूपं यदस्य त्वं यदस्य देवेष्वथ नुमीमांस्यमेव ते मन्ये विदितम् नाहं मन्ये सुवेदेति नो न वेदेति वेद च यो नस्तद्वेद तद्वेद नो न वेदेति वेद च यस्यामतं तस्य मतं मतं यस्य न वेद सः अविज्ञातं विजानतां विज्ञातमभिजानताम् प्रतिबोधविदितं मदममृतत्वं हि विन्दते आत्मना विन्दते वीर्यं विद्यया विन्दते अमृतम् इह चेदवेदी तथा सत्यमस्ति न चेदिहा वेदीन्महती विनष्टिः भूतेषु भूतेषु विचित्य धीराः प्रेत्यास्माल्लोकादमृता भवन्ति तस्य ह ब्रह्मणो विजये देवा अमहीयन्त त ऐक्षन्तास्माकमेवायं विजयो अस्माकमेवायं महीमेति तद्दैषां विजज्ञौ तेभ्यो ह प्रादुर्बभूव तन्न व्यजानत किमिदं यक्षमिति ये अग्निमब्रुवन् जातवेद एतद्विजानीहि किमेतद्यक्षमिति तदेति तदव्यद्रवत्तमभ्यवदत्कोऽसीति अग्निर्वा अहमस्मीत्यब्रवीज्जातवेदा वा अहमस्मीति तस्मिगुंस्त्वयि किं वीर्यमित्यपीदगुं सर्वं दहेयं यदिदं पृथिव्यामिति तृणं निददावेतद्धहेति तदुपप्रेयाय सर्वजवेन तन्न शशाकधक्तुं स तत एव निववृतेनैतद्दशकं विज्ञातुं यदेतद्यक्षमिति अथ वायुमब्रुवन् वायव एतद्विजानीहि किमेतद्यक्षमिति तत्
तद्भद्रभद्रमव्यवदत्कोऽसीति वायुर्वा अहमस्मीत्यब्रवीन् मातरिष्वा वा अहमस्मीति तस्मिकुं त्वयि किं वीर्यमित्यपीदकुं सर्वमाददीयं यदिदं पृथिव्यामिति तस्मै तृणं निददावेतत्कारत्स्वेति तदुपप्रेयाय सर्वजवेन तन्नः शशाका दातुं स तत एव निववृतेनैतद्दशकं विज्ञातुं यदेतद्यक्षमिति अतेन्द्रमब्रुवन् भगवन्नेतद्विजानीहि किमेतद्यक्षमिति तदेति तदव्यद्रव तस्मात्तिरोधते स तस्मिन्नेवाकाशे श्रियमाजगाम बहुशोभमानामुमाहुं हैमवतीं तागुम्होवाच किमेतद्यक्षमिति सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयत्वमिति ततो हैव विदाञ्चकार ब्रह्मेति तस्माद् वा एते देवा अतितरामिवान्यान् देवान् यदग्निर्वायुरिन्द्रस्ते ह्येनन्नेदिष्टम् अस्पर्शुस्ते हेन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद् वा इन्द्रो अतितरामिवान्यान् देवान् स ह्येनन्नेदिष्टम् अस्पर्शस हेन प्रथमो विदाञ्चकार ब्रह्मेति तस्यैष आदेशो यदेतद्विद्युतो व्यद्युददा इति न्यमीमिषदा इत्यधिदैवतम् अथाध्यात्मम् यदेतद्गच्छतीव च मनो अनेन चैतदुपस्मरत्यवीक्षणगुं सङ्कल्पः तत्त्वनं नाम तत्त्वनमित्युपासितव्यं स य एतदेवं वेदाभिहैनकुं सर्वाणि भूतानि संवाञ्छन्ति उपनिषदं वो ब्रूहीत्युक्तात उपनिषत् ब्राह्मीं वावत उपनिषदमब्रूमेति तस्यैतपोधवकर्मेति प्रतिष्ठा वेदाः सर्वाङ्गानि सत्यमायतनम् यो वा एतामेवं वेदापहत्य आत्मानमनन्ते स्वर्गे लोके जेये प्रतिष्ठति ॐ शान्ति शान्ति शान्तिः